श्रीवराहस्तोत्रम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणं। नेति नेति श्रुतिर्वृते यस्य रूपं विनर्णयन् परब्रह्मं हितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तारम् आविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगता भूमिं गजः कमलिनीमिव उद्धारं हितं विष्णुं वन्दे वाराहरूपिणम्। अवधिज्ञो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालाहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगत्स्थितिहेतवे भवनोकां हितं विष्णुं वन्दे वाराहरूपिणम्। इति श्री वराहस्तोत्रं सम्पूर्णम्।